सर्वदेव नमस्कारः ॐ सिद्धि बुद्धि सिद्धिबुद्धिचैताय श्रीमन्महागणाधिपते नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ उमामहेश्वरायभ्यां नमः ॐ वाणिहिरण्यगर्भाभ्यां नमः ॐ शचिपुरन्द्राभ्यां नमः ॐ मातापितृचरणकमलेभ्यो नमः ओम कुल नमः नमः ओम ओम ग्राम नमः ओम स्थान देवताभ्यो नमः ओम वास्तु देवताभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो सर्वे ओं तीर्थेभ्यो नमः ॐ श्री गायत्री देवै नमः ॐ पुण्यं पुण्यां दीर्घमायुरस्तु